किम प्रभावदर्शिना महेन्द्रेण? न महेन्द्रेण, महेन्द्र सदृशेन अनेन राजर्षिणा पुरुर्वसाः। अपकृत खलु दानवैः? स्थाने खलु नारायण ऋषि विलोभन संभविमां दृष्ट्वा व्रीडिताः सर्वा अप्सरस इति। अथवा नेयं तपस्विनः सृष्टिर्भवितुम् अर्हति। अस्याः स्वर्गविदो प्रजापतिरभू चन्द्रोऽनुकान्तप्रभः शृङ्गारैकसः स्वयं नु मदनो मासोऽनुपुष्पाकरः वेदाभ्यासडज कथं नु विषय व्यावृतकौतूहलो निर्मातुं प्रभवेन्मनोहरमिदं रूपं पुराणो मुनि। हला स सखीजनः कुत्र खलु? न अहं शक्ता। सख्य एत प्रियकारिणं संभवयामो राजर्षिं। सूत स्थापय तावद् रथम्। तिष्ठया महाराजो विजयेन वर्धते। भवत्यश्च सखी समागमे। सख्यः एतत् पीडितां मां परिष्वज्ध्ववम्। न खलु ममासीदाशा भूयोऽपि सखीजनं द्रक्ष्यामीति। सर्वथा महाराजः कल्पशतानि पृथ्व्याः पालयन् भवतु। आयुष्यमान् पूर्वस्यां दिशि महता रथवेगेनोपदर्शितः शब्दः। अयं च गगनात् कोऽपि तत्पञ्चामिकराङ्गदः अवरोहितशैलाग्रं तडित्वानिवतो यदः। अहो चित्ररथः। दृष्टया विक्रमहिम्ना वर्धते भवान्। अये गन्धर्वराजः स्वागतं प्रिय सुहृदे। वयस्य महत् खलु तत्र भवन्तौ मध्यो न प्रियमनुष्ठितं भवता पश्य। पुरा नारायणे अहो लता विटप एकावली वैजयन्तिका में लग्ना। दृढं खलु लग्ना दुर्मोचनीयं मम प्रतिभाति। भवतु यतिष्ये तावत्। सखी स्मर तावत् एतत् आत्मनो वचनम्। प्रियमाचरितं लते त्वया मे गमने स्याः क्षणविघ्नमाचरन्त्या यदियं पुनरप्यपाङ्गनेत्रा परिवृतार्धमुखी मया गद्रष्टा तेन कूपश्लेषयं रथं यावदरोहामि। अहो किमिदानीं पृच्छसि? किं तस्य राजर्षेः पुरुर्वसः सत्य मरुतां दृष्टमनः सलौर्पाप। श्रुतं प्रिय सख्याः देवदूतस्य वचनम् अनुमान्यतां महाराज। नास्ति। अयं तस्य रथसौभात् अंशेन अंशो निपीडितः एककृति शरीरेऽस्मिन् शेषम् अङ्गं भुवो भरः। सखी किम् इदानीं विलम्ब्यते? हला अग्रतोऽपि मम कथया उदासीन इव महाराजः। अतित्वरिते अनुक्षिप्त तिरस्करिणिका आसी। अविहा अविहा उपस्थिता देवी तद्वाञ्छायमो भव। भवानपि संवृत्ताकारमास्ताम्। हला किमत्र करणीयम्? अलमावेगेन अन्तर्हिते आवाम् उपवास नियमवेशा राजर्षि महर्षि दृश्यते। तत् न एषेऽहं चिरं स्थास्यति। जयतु जयतु आर्यपुत्रः। जयतु जयतु भर्ता। स्वस्ति भवत्ये। स्वागतं देव्ये। हला स्थाने खलु वयं देवी शब्देनोपचर्यते न किमपि परिगीयते सच्या ओजस्वितया। साधु असूया परां मुखं मन्त्रितम्। आर्यपुत्र पुरस्कृत्य कोऽपि व्रतविशेषो मया सम्पादनीयः। तन् मुहूर्तम् उपरोधः सह्यता। वर्जय माम्। सखी मा खलु मां विस्मर।
वयस्येन संगत त्वम् एव एतन् मया याचितव्या। सुंदरी इयम् इदानीम् अभ्यर्थना। भवितव्यं दूरारूढ खलु प्रणयो सहना ततः ततो वतुः अनुनयनं प्रतिपद्यमाना गुरुशाप सम्मूढ हृदया विस्मृत नियमा स्त्री जन परिहरणीयं कुमारवनं प्रविष्टा। प्रवेशानन्तरं च काननोपान्तवर्तिलता भावेन परिणतम् अस्यापूपम्। अथ किमवस्था स राजर्षिः? तस्मिन् देव कानने प्रियतमां विचिन्नवन् अहोरात्रान् अतिवाहयति। तिष्ठे